सर्वेभ्यो नमो नमः। मित्राणि, अस्माकं सर्वेषां जीवने योग्यव्यवहारस्य महती आवश्यकता भवति। विविधाः नीतयः अस्मान् बोधयन्ति यत् श्रूयतां धर्म सर्वस्वं श्रुत्वा चैवावधार्यताम् आत्मनः प्रतिकूलानि परेषां न समाचरेत्। अर्थात हे मनुष्याः, धर्म सर्वस्वं शृण्वन्तु, श्रुत्वा च व्यवहारे आचरन्तु। यादृशः व्यवहारः अस्मभ्यं न रोचते तादृशः व्यवहारः कदापि अन्यैः सह न करणीयः। अस्तु, नमो नमः।